नमस्ते पुनः स्वागतम्। गतभागे वयं त्रयी वार्ता इत्यनयोः विषये संक्षेपेण ज्ञानं प्राप्तवन्तः। अस्मिन् भागे वयं धर्मः, नीतिः, दण्डनीतिः इति त्रयाणां विषये ज्ञानं प्राप्तुं यतामहे। को नाम धर्मः इति जिज्ञासा यदा युधिष्ठिरेण भीष्मसविधे स्थापितं तदा भीष्मेण इदमुत्तरं दत्तं। धारणात् धर्म इत्याहुः धर्मो धारयते प्रजाः यस्मात् धर्मसंयुक्तं सधर्म इति निश्चयः इति। धारणात् धर्म इत्याहुः, यः धारयति सः धर्मः। यः मनुष्यं धारयति, यः समाजं धारयति, यः एकं व्यक्तिं धारयति, परिवारं धारयति, सः धर्मः। वन विच होल्ड्स इति वदामः खलु, सः धर्मः। प्रजाः धारयते, प्रजाः धारयति अयं धर्मः। पूर्वम् अस्माभिः इतिहासभागे दृष्टमासीत्। नैव राज्यं न राजासीत् न दण्डो न च दाण्डिकः धर्मेणैव प्रजाः सर्वाः रक्षन्ति च परस्परम् इति। तत्र धर्मेणैव प्रजाः रक्षन्ति स्म। एवं च धर्मः आधुनिककाले एकः विषयः प्रसिद्धः अस्ति, सस्टेनेबल गोल्स् इति। सस्टेन् इति शब्दः धारयति इत्यर्थे वर्तते। वन विच हेल्प्स इन सस्टेनिंग इज धर्म। यद् धारणे यत् सहकरोति सः धर्मः। यः धारयते, यः धारयति सः धर्मः। एवं च अपरमपि लक्षणं किञ्चित् दृश्यते धर्मविषये, यतोऽभ्युदय निःश्रेयससिद्धिः सधर्मः इति। यत् येन कर्मणा अभ्युदयः भवति, वृद्धिर्भवति, येन कर्मणा अन्ततो गत्वा मोक्षः लभ्यते, निःश्रेयः लभ्यते, सः धर्मः इत्युच्यते। एवं च धर्मस्य लक्षणम् आदौ उक्तं। धारणात् धर्म इत्याहुः इति व्युत्पत्तिरुक्ता, पश्चात् धर्मस्य लक्षणमपि उक्तम्। इदं लक्षणं यतोऽभ्युदय निःश्रेयससिद्धिः सधर्मः इति लक्षणं वैशेषिकसूत्रे विद्यते। एवं च आदौ अस्माभिः व्युत्पत्तिर्ज्ञाता, पश्चात् अस्माभिः लक्षणमपि ज्ञातम्। अयं धर्मः द्विविधः, सामान्यः विशेषश्च। सामान्यधर्माः के इति वयं पश्यामः अग्रे। तत्र विशेषधर्मे धर्मद्वयं, वर्णाश्रमधर्माः, राजधर्मः इति। एवं च धर्मस्य आदौ भेदद्वयं, सामान्यः विशेषश्च, विशेषे पुनः भेदद्वयं, वर्णाश्रमधर्माः, राजधर्मः इति। तत्र सामान्यधर्मः पुनः धर्मस्य अपरं लक्षणम् इति वक्तव्यं। मनुना यत् प्रस्तुतं तदस्ति धृतिः, क्षमा, दमोस्तेयं, शौचमिन्द्रियनिग्रहः, धीर्विद्या, सत्यमक्रोधः, दशकं धर्मलक्षणम् इति। दश धर्मस्य दशलक्षणानि उक्तानि मनुना। धृतिः धारणसामर्थ्यम् इत्यर्थः। अन्यः अर्थः अस्ति यद्यदस्ति अस्मासु तेनैव सन्तुष्टिः इत्यपि अर्थः तस्य अस्ति। क्षमा, क्षमा नाम पेशेन्स् इति आङ्ग्लभाषायां वदामः। क्षमा यत्किञ्चित् भवतु, आत्मनि विद्यमानं यत् स्थिरत्वं तन्न त्यक्तव्यम् इत्यर्थः। दमः सेल्फ कंट्रोल, आत्मनैर्भर्य, आत्मनि सेल्फ कंट्रोल इति उच्यते। आत्मधारणसामर्थ्यं। यदि क्रोधः आयाति तर्हि क्रोधं धर्तुं सामर्थ्यं स्यात्, कामः यदि स्यात् कामधारणे सामर्थ्यं स्यात् इति दमः इत्यस्य अर्थः। अस्तेयः अचौर्यम् इत्यर्थः, चौर्यं न कर्तव्यं। शौचः शुद्धिः स्यात्। चौर्यं विषये किञ्चित् चिन्तयामः। चौर्यं न केवलं वस्तुनः चौर्यं, कृतिचौर्यमपि चौर्यमेव, चिन्तनचौर्यमपि चौर्यमेव। एवं च एतादृशानि चौर्याणि न कर्तव्यानि। आधुनिककाले वयं यदा अनुसन्धानपत्रम् अथवा शोधपत्रं लिखामः तदा प्रायः वयं जानीमः यत् शोधपत्रलेखनसमये प्लेजरिसं न कर्तव्यम् इति वदन्ति। प्लेजरिसं नाम कृतिचौर्यमेव। अतः अस्तेयशब्देन चौर्यं न कर्तव्यम् इति यदा वदामः, न केवलं वस्तुनः चौर्यम् अपि तु मनुष्यचौर्यम्, अपहरणादिकं न कर्तव्यं,
कृतिचौर्यं न कर्तव्यं, चिन्तनादीनां चौर्यं न कर्तव्यम् इत्यर्थः। ततः शौचः, शौचः त्रिविधः शौचः अत्र चर्च्यते, मानसः, वाचिकः, पुनः शारीरिकः, एवं त्रिविधः अपि शौचः तत्र अनुसन्धेयः। ततः इन्द्रियनिग्रहः, इन्द्रियेषु निग्रहः, इन्द्रियधारणसामर्थ्यं स्यात्। धी विषये ज्ञायते बुद्धिः, विद्या, सत्यम्, एवं अक्रोधः, एवं क्रोधराहित्यम् इत्यर्थः। एवञ्च एते 10 ये सन्ति, एतेषां धर्मः इति व्यवहारः। सामान्य एते धर्माः सर्वैः अपि पालनीयाः। अत्र चाणक्यः अपरमपि किञ्चित् योजयति, अहिंसा इति, सर्वेषाम् अहिंसा इति योजयति। अहिंसा नाम वाचिकी, मानसिकी, शारीरिकी हिंसा न कर्तव्या इत्यर्थः। त्रिविधा अपि हिंसा तत्र न स्यात्। क्रोधेन एव खलु हिंसा जायते, एवं च क्रोध एव न कर्तव्यः इति मनुर्ब्रवीति। तावदेव भेदः, तावानेव तत्र भेदः भवतु। एवं च सत्यशब्देन, पुनः सत्यशब्दं किञ्चिदिव अवलोकयामः। सत्यम् इति यदुच्यते तत् मया यद् उक्तम् अथवा मया यद् उच्यते तद् मया अवश्यं करिष्यते इत्यपि सत्यं, मया यद् उक्तं तद् मया कृतम् इत्यपि सत्यं। बहुधा श्वः अहम् एवं करिष्यामि इति वदामः, वयं यदि न कुर्मः तर्हि वयं सत्यवक्तारः न इत्यर्थः। भवन्तः बहूनि उदाहरणानि तत्र अस्माकम् इतिहासेषु पश्यन्ति। भीष्मः वदति अहम् आजीवनं ब्रह्मचर्यं पालयामि इति, सः आजीवनं ब्रह्मचर्यं पालितवान्, तत् सत्यम्। एवं बहुषु विषयेषु सत्यस्य प्रासङ्गिकतां वयं पश्यामः। परन्तु आधुनिककाले वयं सत्यशब्दस्य अर्थं केवलं यद् मया पूर्वं कृतं तदधुना यथावत् कथयामि उत न इति पर्यन्तमेव सीमितं वर्तते। यदहम् अद्य वक्ष्यामि तदहं करिष्यामि इति विषये सत्यशब्दस्य प्रयोगः न दृश्यते। परन्तु शास्त्रेषु सत्यशब्दस्य प्रयोगः भूतभविष्यद्वर्तमानेषु विद्यते इति अस्माभिः अवगन्तव्यम्। इति धर्मस्य 10 लक्षणानि मनुना उक्तानि। वर्णधर्माः के? इदानीं सामान्यधर्मः अस्माभिः दृष्टः। विशेषधर्मे वर्णधर्माः, आश्रमधर्माः, राजधर्माश्च वर्तन्ते। राजधर्मः नाम अर्थशास्त्रं सम्पूर्णमपि राजधर्मः, अतः तद्विषये पृथक् न उच्यते। वर्णाश्रमधर्मविषये ईषदिव यथा कौटिल्यं वयं पश्यामः। तत्र वर्णधर्मविषये तत्र 4 वर्णाः, ब्राह्मणः, क्षत्रियः, वैश्यः, शूद्रः इति। धर्मः एषः वर्णधर्मः वैश्विकः भवति। वर्णशब्दः कथमुत्पन्नः? वृञ्वर्णे, चयनार्थे। वृञ्वर्णे नाम चयनार्थे अयं शब्दः वर्तते। अर्थात् व्रियते इति वर्णः, यच्चीयते इति वर्णः, वन विच इज चोजन इज वर्ण। इदानीं जन्मना कश्चित् ब्राह्मणः स्यात्, परन्तु पश्चात् सः किञ्चित् तादृशं कर्म करोति जीवनयापनार्थं यद् वस्तुतः वैश्यधर्म भवति, तर्हि सः जन्मना ब्राह्मणः, कर्मणा वैश्यः भवति। कश्चित् जन्मना क्षत्रियः स्यात्, परन्तु अध्ययनादिभिः सः कदाचित् ब्राह्मणकर्म करोति, तर्हि सः ब्राह्मणः भवति। एवं जन्मना कर्मणा च वर्णः निश्चीयते। कानि कर्माणि तत्र वर्णानां विहितानि तत् आदौ पश्यामः। स्वधर्मो ब्राह्मणस्य अध्ययनम्, अध्यापनं, यजनं, याजनं, दानं, प्रतिग्रहश्चेति इति 6 कर्माणि तत्र ब्राह्मणस्य प्रोक्तानि। अध्ययनं स्पष्टम्, अध्यापनं पाठनम् इत्यर्थः, यजनं यागकरणं, स्व आत्मार्थं यागकरणं, याजनं अन्येषां यजमानार्थं यागस्य करणं, तद् याजनं, दानं कश्चित् दानं ददाति चेत् दानं कस्मैचित् अपेक्षिताय किञ्चित् यद्दीयते तद्दानं, प्रतिग्रहः स्वीकारः अपि, स्वीकारविषये ब्राह्मणस्यैव तत्र अधिकारः न अन्येषां दानस्वीकारे। ततः क्षत्रियस्य अध्ययनं, यजनं,
दानं शस्त्राजीवः भूतरक्षणं क्षत्रियस्य प्रधानं कर्म अस्ति भूतरक्षणं सर्वेषां जीवानां रक्षणं क्षत्रियस्य प्रधानं कर्म तेन सह स अध्ययनमपि कुर्यात् यजनमपि कुर्यात् दानमपि कुर्यात् अत एव राज्ञः चतस्रः विद्याः तत्र प्रोक्तः अध्ययनम् इति पक्षे वैश्यस्य अध्ययनं यजनं दानं कृषिपाशुपाल्ये वाणिज्या च वार्ता अध्ययनं यजनं दानम् इति यदस्ति तत् त्रयाणां वर्णानां तत् समानं ब्राह्मणानां क्षत्रियाणां वैश्यानाम् एतत् समानम् अध्ययनं यजनं दानं कृषिपाशुपाल्ये वाणिज्या वैश्यस्य किञ्चित् विशिष्टं शूद्रस्य द्विजातिशुश्रूषा अन्येषां सेवा वार्ता कारुकुशीलवकर्म च कारुकुशीलवकर्म नाम कारुकर्म कुशीलवकर्म कारुकर्म नाम इदं यथा लौहकारः भवति पुनः रजकः भवति एतादृशानि कर्माणि यानि भवन्ति वस्त्रप्रक्षालनं पुनः लौहकार्यम् अथवा सुवर्णकार्यम् एतत् सर्वमपि तत्र कारुकर्म इति उच्यते कुशीलवकर्म नाम नाटकादिकं नाट्यादिकं यत् क्रियते तत् कुशीलव गानादिकं तत् कुशीलवकर्म इदानीम् एते वर्णाः ये सन्ति ते केवलं प्राचीनकाले आसन् अस्मिन् काले न सन्ति इति वक्तुं न शक्यते अस्मिन्नपि एतत् वैश्विककल्पना काचिदस्ति येऽपि अध्ययनम् अध्यापनं कुर्वन्ति ते सर्वेपि ब्राह्मणाः इदानीम् आधुनिके काले यदि पश्यामः तर्हि ये अध्यापकाः सन्ति विश्वविद्यालयेषु विद्यालयेषु ये अध्यापकाः अध्यापयन्ति गुरुकुलेषु च ये अध्यापकाः अध्यापयन्ति अध्ययनं च कुर्वन्ति ते सर्वेपि ब्राह्मणाः ये देशरक्षां कुर्वन्ति ते क्षत्रियाः आरक्षकाः ये सन्ति ते क्षत्रियाः ये वाणिज्यं कुर्वन्ति कृषिकार्यादिकं कुर्वन्ति ते वैश्याः ये एतेषां त्रयाणामपि सहकारं कुर्वन्ति ते शूद्राः इत्येवम् एते वर्णाः केवलम् अस्मद्देशे इति न आविश्वम् एते वर्णाः विद्यन्ते विविधेषु कालेषु विविधरूपेण एते वर्णाः विद्यन्त एव इति वर्णव्यवस्था राज्ञा एतेषां वर्णानां धर्मः ज्ञातव्यः तदनुसारं सः धर्मः तेन पालनीयः पुनः प्रजा यथा धर्माणां पालनं कुर्यात् तथा व्यवस्थाञ्च कुर्यात् ततः आश्रमधर्माः आश्रमे चत्वारः आश्रमाः ब्रह्मचर्यं गार्हस्थ्यं वानप्रस्थः परिव्राजकः इति ब्रह्मचर्यं नाम छात्रावस्था गार्हस्थ्यं नाम विवाहोत्तरं कालः विवाहानन्तरं वानप्रस्थः एकः कालः आगते रिटैर्मेण्ट् एज् इति वदामः वानप्रस्थः ततः सन्न्यासः इति चत्वारः आश्रमाः प्रत्येकमपि आश्रमस्य केचन धर्माः सन्ति यथा ब्रह्मचारिणः अध्ययनं गुरुशुश्रूषा धर्मः गृहस्थस्य प्रजोत्पादनं पुनः अन्येषां त्रयाणाम् आश्रमाणां परिपालनम् एतत् सर्वं गृहस्थस्य धर्मः वानप्रस्थस्य धर्मः गृहस्थादीनां बोधनं पुनः वने स्थित्वा फलाहारादिकं कर्तव्यम् इत्युक्ते कर्मजीवनात् मुक्तिः इत्यर्थः परिव्राजकस्य लोकस्य परित्यागः इत्युक्ते लोकस्य परित्यागः लोकेन सह सम्बन्धः न स्यात् इत्यर्थः निष्किञ्चनत्वं सङ्गत्यागः भैक्षव्रतत्वम् एतत् सर्वं सन्न्यासिनः अथवा परिव्राजकस्य धर्माः इति धर्मविषयः अधुना धर्मः अस्माभिः अवगतः धर्मः अपि द्विविधः धर्मः दृष्टः अस्माभिः धर्मे अपि द्विविधं लक्षणम् अस्माभिः अवलोकितम् एकं लक्षणं यद् मनुना उक्तं धृतिः क्षमा अस्तेय इत्यादिकं द्वितीयं लक्षणं यतोऽभ्युदयनिःश्रेयससिद्धिः सधर्मः इति अपरं लक्षणं दृष्टम् अत्र विशेषः कश्चिदस्ति एतद्वयम् अग्रे द्रक्ष्यामः द्वयोः अपि लक्षणयोः ईषद्विशेषः वर्तते तदुदाहरणसहितं वयम् अग्रे द्रक्ष्यामः का नाम नीतिः इति आदौ अवगच्छामः नयनान्नीतिरुच्यते यदस्मभ्यः मार्गं बोधयति अग्रे नयति यदस्मान् सा नीतिः भवति सा अमलप्रज्ञा भवति तत्र कोऽपि दोषः न भवति तस्मिन् किञ्चित् उन्नतकार्यार्थं स्वार्थं विहाय किञ्चित् क्रियते स्वार्थराहित्यं यदस्ति सा नीतिः भवति
शुभाशुभ विवेकं कर्तुं तदनुसारञ्च प्रवर्तितुं समर्थं करोति। किं शुभं किम् अशुभं तदनुसारम् अग्रे भविष्यं दृष्ट्वा, यतोहि प्रज्ञा इत्युक्तं खलु, भविष्यावलोकनं कृत्वा मया अद्य यत् कर्म क्रियते तेन तत् शुभं भवति वा अशुभं भवति वा इति ज्ञानं ददाति, तस्मिन् समर्थं करोति नीतिः। यः नीतिमान् भवति सः देवस्थानं प्राप्नोति, स एव देवत्वसाधनं भवति इति नीतिकल्पतरुः इति ग्रन्थे तत्र स्पष्टम् उल्लिखितं वर्तते। इदानीं वयं धर्मः पुनः नीतिः इत्यनयोः भेदम् अवगन्तुं यतामहे। धर्मस्य लक्षणद्वयं दृष्टम् अस्माभिः, धृतिः क्षमा इत्यादिकं। मनुना यदुक्तं दशकं धर्मलक्षणम् इति। पुनः वैशेषिकसूत्रं दृश्यते, यतोऽभ्युदय निःश्रेयस सिद्धिः स धर्मः। यतः अभ्युदयः अस्ति निःश्रेयः अस्ति स धर्मः, तत् किञ्चिद्वा भवतु, परन्तु अभ्युदयः निःश्रेयसः केवलम् आत्माभ्युदयः निःश्रेयस इति न, लोकस्य अभ्युदयः इति दृष्ट्या चिन्तनीयं। तत्र अन्यस्य हानिः न स्यात्, तादृशः अभ्युदयः, तादृशः निःश्रेयः स्यात्। भवतु, इदानीं त्रयः सन्ति महाभारते, त्रीणि पात्राणि सन्ति। एकः भीष्मः, द्वितीयः युधिष्ठिरः, तृतीयः कृष्णः। एतेषु त्रिषु किं वयं भीष्मं भगवान् इति वदामः? न। किं वयं युधिष्ठिरं भगवान् इति वदामः? न। कृष्णं वयं भगवान् इति वदामः। कुतः एवं? किं भीष्मः धर्मपालकः नासीत्? आसीदेव। यतोहि कृष्णः स्वयं ब्रवीति युधिष्ठिरं गत्वा धर्मविषये ज्ञानं प्राप्य आगच्छतु इति। युधिष्ठिरः सः तु साक्षात् धर्मस्य पुत्रः, सः साक्षात् धर्मस्य अपरः विग्रहः इत्युच्यते। कृष्णस्य विषये सः धर्मस्य विग्रहः वा, सः धर्मं जानाति वा इति सः धर्मस्य पुत्रः वा इत्येतानि वचनानि न सन्ति। तथापि वयं कृष्णं भगवान् इति वदामः। किं तत्र कारणं स्यात्? अस्तु, अवलोकयामः। भीष्मः एकं शपथं गृह्णाति, एकं सत्यं वदति। किमिति? अहम् अद्य आरभ्य ब्रह्मचर्यं पालयामि इति सत्यवतीं प्रति ब्रवीति। अहम् इदं राज्यं न पालयामि कदाचित् इति सत्यवतीं प्रति ब्रवीति। एकः कालः आगतः यदा तत्र राज्ये न कश्चिदासीत् यः राज्यपालने समर्थः आसीत्। तदा सत्यवती स्वयम् आगत्य भीष्मं प्रति ब्रवीति, अस्तु भवता तस्मिन् काले तादृशः सन्दर्भः कश्चिदासीत् इति कृत्वा भवतः स निर्णयः स्वीकृतः, अङ्गीकरोमि। इदानीम् अयं कालः न समीचीनः, राज्यं न कस्यचित् वर्तते, राज्ये न कश्चित् समर्थः अस्ति यः राज्यं परिपालयितुं शक्नोति भवदृते, अतः भवान् निर्णयं परिवर्तयतु। परन्तु भीष्मः वदति, न अहं निर्णयं परिवर्तयामि, अहं धर्मपरिपालकः अस्मि। मनुना यानि लक्षणानि उक्तानि तत्र सत्यमेकं लक्षणम्, अहं सत्यस्यैव परिपालनं करिष्यामि नान्यस्य इति वदति। तस्य सः यः निर्णयः अस्ति, सः निर्णयः पश्चात् हस्तिनापुरस्य नाशे कारणमभूत् इति वयं जानीमः एव। यदि भीष्म एव राजा अभविष्यत् तर्हि प्रायः हस्तिनापुरस्य कथा काचिदन्या अभविष्यत्। आस्ताम्, इदमेकं। द्वितीय, युधिष्ठिरः एकं निर्णयं स्वीकृतवान् आसीत् यत् यः कश्चित् माम् अक्षक्रीडायाम् आह्वयति, यः कश्चित् माम् अक्षक्रीडार्थम् आह्वयते, अहं तं कदापि न इति न ब्रवीमि इति तस्य एकं वचनम् आसीत्। अतः स एकवारं पराजितः, राज्यं पुनः प्राप्तवान्, तथापि पुनः यदा शकुनिः आहूतवान्, पुनरपि क्रीडितवान्, पुनरपि पराजयं प्राप्तवान्, पुनः ततः परं पुनः सः वनं गतवान्, सपाण्डवं स वनं गतवान्। एषा स्थितिः पश्यन्तु, ज्ञात्वापि यदि परिवर्तनं न क्रियते कदाचित् तदा नाशाय कल्पते इति ज्ञायते। तत्र कारणम् इदमस्ति, एतौ द्वौ यौ स्तः, भीष्मः वा युधिष्ठिरः वा,
एते सामान्यधर्मलक्षणं पालितवन्तः, मनुना यानि धर्मलक्षणानि उक्तानि तानि ते सम्यक् पालितवन्तः, अतः ते धर्मज्ञा एव, धर्मपरिपालका एव। परन्तु न भगवत्स्थानं प्राप्तवन्तः, यतोहि काले धर्मस्य मॉडिफिकेशन् यद्भवति, काले धर्मः ईषत् परिवर्तनीयः भवति, तत् तैः न कृतं। लोकस्य अभ्युदयार्थं यत् कर्तव्यमासीत् तत् तैः न कृतम् इति कृत्वा ते भगवत्स्थानं न प्राप्तवन्तः। कृष्णः तत् कृतवान्, कृष्णः नीतिमान् आसीत्, काले काले सः ईषत् परिवर्तनं करोति स्म। वयं बहुधा वदामः कृष्णः अधर्मम् आचरितवान् इति, सः अधर्मः न, लोकस्य अभ्युदयार्थं यत् कर्तव्यमस्ति, दुष्टानां संहारार्थं यत् कर्तव्यम् अस्ति, तत् कदाचित् ईषद्धर्मात् च्युतमिव भाति, परन्तु सः अधर्मः नास्ति, सः नीतिः इत्युच्यते। अतः नीतिमान् सः भगवत्स्थानं प्राप्तवान् इति नीतिः धर्मः अनयोः भेदः। अधुना दण्डनीतिः नाम का इति अवगच्छामः। आन्वीक्षिकी त्रयीवार्तानां योगक्षेमसाधनो दण्डः। अस्माभिः दृष्टं तिस्रः विद्याः सन्ति इति। आन्वीक्षिकी त्रयीवार्ता इति दण्डनीतिरपि एका विद्या, परन्तु सा दण्डनीतिः आन्वीक्षिकी त्रयीवार्तानां योगक्षेमसाधनः। प्राप्तिः लाभश्च योगक्षेमसाधनः सः दण्डः, तस्य नीतिः दण्डनीतिः। यः आन्वीक्षिकी त्रयीवार्तानां योगः प्राप्तिविषये चिन्तयति, पुनः तस्य वृद्धिविषये अपि चिन्तयति, सा नीतिः दण्डनीतिः इति उच्यते। एषः दण्डः त्रिप्रकारकः, त्रयः प्रकाराः सन्ति, विविधैः आचार्यैः तत्तत् प्रकारः अनुष्ठेयः इति उक्तः वर्तते। तत्र केचन आचार्याः वदन्ति तीक्ष्णदण्डः देयः इति, दण्डः तीक्ष्णः स्यात् इति। किं भवन्तः अङ्गीकुर्वन्ति? न कश्चित् अङ्गीकरिष्यति, यतोहि तीक्ष्णदण्डः भूतानाम् उद्वेजनीयो भवति। सर्वेपि जनाः ये सन्ति समाजे ते सर्वेपि भीताः भवन्ति, कदापि प्रीत्या राजानं न उपसर्पन्ति, समाजस्य हानिरेव तत्र स्यात्, कदाचित् विरुद्धमपि तिष्ठेयुः जनाः। अस्तु तर्हि केचन आचार्याः तद्विरुद्धं वदन्ति मृदुदण्डः भवतु इति। दण्डः अतीव मृदुः स्यात्, यः कोऽपि यत्किञ्चिद्वा करोतु तस्य दण्डः न देयः, देयः चेदपि अल्पः दण्डः देयः इति चेत् चाणक्यः वदति मृदुदण्डः परिभूयते। यदा मृदुदण्डः भवति जनाः यथेष्टं लोके व्यवहरन्ति, मात्स्यन्यायः न, यथेष्टं यदि मृदुदण्डः भवति जनाः यथेष्टं व्यवहरन्ति, यः यदिच्छति तत् करोति। लोकः धर्मभ्रष्टः भविष्यति, ब्रह्मचारी अर्जयितुमुद्युक्ते, सन्यासी गृहस्थः भविष्यति, गृहस्थी सन्यासी भविष्यति, एवं धर्मक्लेशः भवेयुः। अतः चाणक्यः ब्रूते यथार्हदण्डः पूजनीयः, दण्डः यथार्हः स्यात्, दोषानुगुणं वा दण्डः देयः। ट्याक्स् अपि यदि क्रियते तर्हि तदनुगुणमेव देयं, यस्य यत् सामर्थ्यं तादृशं तत्र देयम् इति। यदि दोषः महान् अस्ति तर्हि महादण्डः, दोषः अल्पः चेत् अल्पदण्डः। मनुष्यशरीरादिकं दृष्ट्वा तत्र दण्डः कल्पनीयः, मनुष्यस्य कर्मादिकं दृष्ट्वा तत्र दण्डः कल्पनीयः इत्येवं यथार्हदण्डः पूज्यते इति चाणक्यः ब्रवीति। यतोहि सुविज्ञातप्रणीतो हि दण्डः प्रजा धर्मार्थकामैः योजयति। यदि सम्यक् प्रणीतः स्यात् दण्डः तर्हि प्रजाः सुष्ठु धर्म अर्थकामैः योजयति, अन्यथा एतैः समाजः विच्युतः स्यात्। दुष्प्रणीतः दण्डः प्रजासु कामक्रोधमुत्पादयति, वानप्रस्थमेव कोपयति, का कथा न परिव्राजकस्य। अतः दण्डः सुप्रणीतः स्यात्। यदि अस्तु दण्ड एव मास्तु इति यदि कथयामः तर्हि मात्स्यन्यायम् उद्भावयति। यः बलवान् भवति सः बलरहितं पीडयिष्यति,
अतः दण्डः तु अवश्यं भवेत्, परन्तु सः दण्डः सुविज्ञातप्रणीतः स्यात् इति चाणक्यः ब्रूते। एवं च अस्मिन् भागे वयं धर्मः नाम कः, नीतिः नाम का, धर्मनीत्योः कः भेदः, दण्डनीतिः का इत्येतान् अंशान् ज्ञातवन्तः। धन्यवादः। पुनर्मिलामः।